अत्यन्तं सन्ततं त्वं प्रदिशपदयुगे हन्त सन्तापभाजाम् अस्माकं भक्तिमेकां भगवतौ तते माधवस्याथवायोः साभ्रोष्णाभीषुशुभ्रप्रभमभयनभो भूरिभूभृद्विभूति भ्राजिष्णुर्भूर्भूणां भवनमपि विभो भेदि बभ्रे बभूवे येन भ्रूविभ्रमस्ते भ्रमयतु सुभृशं बभ्रुवद्दुर्भृताशान् भ्रान्तिर्भेदावभासस्त्विति भयमभिभूः भोक्षतो मायि भिक्षून् ये मुं भावं भजन्ते सुरमुखसुजनाराधितं ते तृतीयम् भासन्ते भासुरैस्ते सहचरचलितैश्चामरैश्चारुवेषाः वैकुण्ठे कण्ठलग्नस्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचभरसुलभाश्लेषसम्मोदसान्द्राः आनन्दान् मन्दमन्दा ददति हि मरुतः कुन्दमन्दारनन्द्या वर्तामोदान् दधाना मृदुपदमुदितोद्गीतकैः सुन्दरीणाम् वृन्दैरावन्द्यमुक्तेन्द्वहिमगुमदनाहीन्द्रदेवेन्द्रसेव्ये मौकुन्दे मन्दिरेऽस्मिन्नविरतमुदयन्मोदिनाम् देवदेव उत्तप्तात्युत्कटत्विट्प्रकटकटकटध्वानसङ्घट्टनोद्यत विद्युद्व्यूढस्फुलिङ्गप्रकरविकिरणोत्क्वाथिते बाधिताङ्गान् उद्गाढं पात्यमाना तमसि तत इतः किङ्करैः पङ्किलेते पङ्क्तिर्ग्राम्णां गरिम्णा ग्लपयति हि भवद्वेषिणो विद्वदाद्य अस्मिन्नस्मद्गुरूणां हरिचरणचिरध्यानसन्मङ्गलानां युष्माकं पार्श्वभूमिं धृतरणरणिकस्वर्गिसेव्यां प्रपन्नः यस्तोदास्ते स आस्तेऽधिभवमसुलभक्लेशनिर्मोकमस्त प्रायानन्दं कथञ्चिन्न वसति सततं पञ्चकष्टेति कष्टे क्षुत्क्षामान् रूक्षरक्षोरदखरनखरक्षुण्णविक्षोभिताक्षान् आमग्नानन्धकूपे क्षुरमुखमुखरैः पक्षिभिर्विक्षताङ्गान् पूयासृङ्मूत्रविष्ठा कृमिकुलकलिले तत्क्षणा क्षिप्तशक्त्याद्यस्त्रव्रातार्दितांस्त्वद्विष उपजिहते वज्रकल्पाजलोकाः मातर्मे मातरिष्वन् पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामिन् सर्वान्तरात्मन्न जरजरयितर्जन्ममृत्यामयानाम् गोविन्दे देहि भक्तिं भवति च भगवन्नूर्जितां निर्निमित्ताम् निर्व्याजां निश्चलां सद्गुणगणबृहतीं शाश्वतीमाशुदेव विष्णोरत्युत्तमत्वादखिलगुणगणैस्तत्र भक्तिं गरिष्ठां संश्लिष्टे श्रीधराभ्याममुमथ परिवारात्मना सेवकेषु यः सन्धत्ते विरिञ्चिश्वसनविहगपानन्त रुद्रेन्द्रपूर्वेष्वाध्यायंस्तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्तम् तत्त्वज्ञान्मुक्तिभाजः सुखयसि हि गुरो योग्यता तारतम्यादाधत्से मिश्रबुद्धींस्त्रिदिवनिरयभूगोचरान्नित्यबद्धान् तामिस्रान्धादिकाख्ये तमसि सुबहुलं दुःखयस्यन्यथाज्ञान् विष्णोराज्ञाभिरित्थं श्रुतिशतमितिहासादिचाकर्णयामः वन्देऽहं तं हनूमानिति महितमः।